ओम श्री गणेशाय नमः। वैमोचन मंगल स्तोत्र आर्थिक तंगी निवारण हेतु। वैमोचन मंगल स्तोत्र। मंगलो भूमिपुत्रस्य वैमहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकामविरोधकः लोहितो लोहिताशाक्षो सामगानां कृपाकरः धरात्मजो कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् व्ययं न जायते तस्य धनं शीघ्रम् अवाप्नुयात् धर्मे गर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं तं मङ्गलं परमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नरभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अंगारको महाभागो भगवन् भक्तवत्सलो त्वां नमामि ममाशेषो ममवाञ्छो विनाशयः वैमरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतीवक्रदुधारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षरात् विरञ्ची शक्वविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः वैमदारिद्र्यदुःखेन शत्रूणां च भयाततः एभिर्द्वादशभिः श्लोकैर्ये स्तौति च धरासुतां मातिं श्रियमवाप्नोति यपरो धनदो युवा इति स्कन्दपुराणे भार्गवप्रोक्तां वैमरोत्मोचनमङ्गलस्तोत्रं सम्पूर्णम् मंगलो भूमिपुत्रस्य वैमहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकामविरोधकः लोहितो लोहिताशाक्षो सामगानां कृपाकरः धरात्मजो कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् व्ययं न जायते तस्य धनं शीघ्रम् अवाप्नुयात् धर्मे गर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं तं मङ्गलं परमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नरभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अंगारको महाभागो भगवन् भक्तवत्सलो त्वां नमामि ममाशेषो ममवाञ्छो विनाशयः वैमरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतीवक्रदुधारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षरात् विरञ्ची शक्वविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः वैमदारिद्र्यदुःखेन शत्रूणां च भयाततः एभिर्द्वादशभिः श्लोकैर्ये स्तौति च धरासुतां
मातिं श्रियमवाप्नोति यपरो धनदो युवा इति स्कन्दपुराणे भार्गवप्रोक्तां वैनरोत्मोचनमङ्गलस्तोत्रं सम्पूर्णाम्। मङ्गलो भूमिपुत्रस्य विहरता धनप्रदः स्थिरासनो महाकायः सर्वकामविरोधकः लोहितो लोहिताशाक्षो सामगानां कृपाकरः धरात्मजो कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् व्ययं न जायते तस्य धनं शीघ्रम् अवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं तं मङ्गलं परमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नरभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित्। अंगारको महाभागो भगवन् भक्तवत्सलो त्वां नमामि ममाशेषो ममवाञ्छो विनाशयः वैरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतीवक्रदुधारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षरात् विरञ्ची शक्वविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः विमदारिद्र्यदुःखेन शत्रुरां च भयाततः एभिर्द्वादशभिः श्लोकैर्ये स्तौति च धरासुतां मातिं श्रियमवाप्नोति यपरो धनदो युवा इति स्कन्दपुराणे भार्गवप्रोक्तां वैनरोत्मोचनमङ्गलस्तोत्रं सम्पूर्णम्। मङ्गलो भूमिपुत्रस्य विहरता धनप्रदः स्थिरासनो महाकायः सर्वकामविरोधकः लोहितो लोहिताशाक्षो सामगानां कृपाकरः धरात्मजो कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् व्ययं न जायते तस्य धनं शीघ्रम् अवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं तं मङ्गलं परमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नरभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित्। अंगारको महाभागो भगवन् भक्तवत्सलो त्वां नमामि ममाशेषो ममवाञ्छो विनाशयः वैरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतीवक्रदुधारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षरात् विरञ्ची शक्वविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः विमदारिद्र्यदुःखेन शत्रुरां च भयाततः एभिर्द्वादशभिः श्लोकैर्ये स्तौति च धरासुतां
मातिं श्रियमवाप्नोति यपरो धनदो युवा इति स्कन्दपुराणे भार्गवप्रोक्तां वैनरोत्मोचनमङ्गलस्तोत्रं सम्पूर्णाम्। मङ्गलो भूमिपुत्रस्य वैनहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकामविरोधकः लोहितो लोहिताशाक्षो सामगानां कृपाकरः धरात्मजो कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् व्ययं न जायते तस्य धनं शीघ्रम् अवाप्नुयात्। धर्मे गर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं तं मङ्गलं परमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित्। अङ्गारको महाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेषो ममवाञ्छुविनाशयः वैरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतीवक्रदुरारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षरात् विरञ्चि शक्वविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः विमदारिद्र्यदुःखेन शत्रुरां च भयाततः एभिर्द्वादशभिः श्लोकैर्ये स्तौति च धरासुतां मातिं श्रियमवाप्नोति यपरो धनदो युवा इति स्कन्दपुराणे भार्गवप्रोक्तां वैनरोत्मोचनमङ्गलस्तोत्रं सम्पूर्णाम्। लोहिताशाक्षो सामगानां कृपाकरः धरात्मजो कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् व्ययं न जायते तस्य धनं शीघ्रम् अवाप्नुयात्। धर्मे गर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं तं मङ्गलं परमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित्। अङ्गारको महाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेषो ममवाञ्छुविनाशयः वैरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतीवक्रदुरारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षरात् विरञ्चि शक्वविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः विमदारिद्र्यदुःखेन शत्रुरां च भयाततः एभिर्द्वादशभिः श्लोकैर्ये स्तौति च धरासुतां मातिं श्रियमवाप्नोति यपरो धनदो युवा इति स्कन्दपुराणे भार्गवप्रोक्तां वैनरोत्मोचनमङ्गलस्तोत्रं सम्पूर्णाम्।
मंगलो भूमिपुत्रस्य विनहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकामविरोधकः लोहितो लोहिताशाक्षो सामगानां कृपाकरः धरात्मजो कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् व्ययं न जायते तस्य धनं शीघ्रम् अवाप्नुयात् धर्मे गर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं तं मङ्गलं परमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नरभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अंगारको महाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेषो ममवाञ्छो विनाशयः व्यवरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतीवक्रदुदारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षरात् विरञ्ची शक्वविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः विमदारिद्र्यदुःखेन शत्रुरां च भयाततः एभिर्द्वादशभिः श्लोकैर्ये स्तौति च धरासुतां मातिं श्रियमवाप्नोति यपरो धनदो युवा इति स्कन्दपुराणे भार्गवप्रोक्तां वनरोत्मोचनमङ्गलस्तोत्रं सम्पूर्णाम् मंगलो भूमिपुत्रस्य विनहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकामविरोधकः लोहितो लोहिताशाक्षो सामगानां कृपाकरः धरात्मजो कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् व्ययं न जायते तस्य धनं शीघ्रम् अवाप्नुयात् धर्मे गर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं तं मङ्गलं परमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नरभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अंगारको महाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेषो ममवाञ्छो विनाशयः व्यवरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतीवक्रदुदारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षरात् विरञ्ची शक्वविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः विमदारिद्र्यदुःखेन शत्रुरां च भयाततः एभिर्द्वादशभिः श्लोकैर्ये स्तौति च धरासुतां मातिं श्रियमवाप्नोति यपरो धनदो युवा इति स्कन्दपुराणे भार्गवप्रोक्तां वनरोत्मोचनमङ्गलस्तोत्रं सम्पूर्णाम्
मङ्गलो भूमिपुत्रस्य विमहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकामविरोधकः लोहितो लोहिताशाक्षो सामगानां कृपाकरः धरात्मजो कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् व्ययं न जायते तस्य धनं शीघ्रम् अवाप्नुयात् धर्मे गर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं तं मङ्गलं परमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नरभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अङ्गारको महाभागो भगवन् भक्तवत्सलो त्वां नमामि ममाशेषो ममवाञ्छुविनाशयः व्यवरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतीवक्रदुदारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षरात् विरञ्ची शक्वविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः विमदारिद्र्यदुःखेन शत्रुरां च भयाततः एभिर्द्वादशभिः श्लोकैर्ये स्तौति च धरासुतां मातिं श्रियमवाप्नोति यपरो धनदो युवा इति स्कन्दपुराणे भार्गवप्रोक्तां वनरोत्मोचनमङ्गलस्तोत्रं सम्पूर्णाम् मङ्गलो भूमिपुत्रस्य विमहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकामविरोधकः लोहितो लोहिताशाक्षो सामगानां कृपाकरः धरात्मजो कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् व्ययं न जायते तस्य धनं शीघ्रम् अवाप्नुयात् धर्मे गर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं तं मङ्गलं परमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नरभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अङ्गारको महाभागो भगवन् भक्तवत्सलो त्वां नमामि ममाशेषो ममवाञ्छुविनाशयः व्यवरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतीवक्रदुदारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षरात् विरञ्ची शक्वविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः विमदारिद्र्यदुःखेन शत्रुरां च भयाततः एभिर्द्वादशभिः श्लोकैर्ये स्तौति च धरासुतां मातिं श्रियमवाप्नोति यपरो धनदो युवा इति स्कन्दपुराणे भार्गवप्रोक्तां वनरोत्मोचनमङ्गलस्तोत्रं सम्पूर्णाम्
मङ्गलो भूमिपुत्रस्य विमहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकामविरोधकः लोहितो लोहिताशाक्षो सामगानां कृपाकरः धरात्मजो कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् व्ययं न जायते तस्य धनं शीघ्रम् अवाप्नुयात् धर्मे गर्वसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं तं मङ्गलं परमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नरभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अंगारको महाभागो भगवन् भक्तवत्सलो त्वां नमामि ममाशेषो ममवाञ्छो विनाशयः व्यवरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतीवक्रदुधारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षरात् विरञ्ची शक्वविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः विमदारिद्र्यदुःखेन शत्रुरां च भयाततः एभिर्द्वादशभिः श्लोकैर्ये स्तौति च धरासुतां मातिं श्रियमवाप्नोति यपरो धनदो युवा इति स्कन्दपुराणे भार्गवप्रोक्तां वृणरोत्मोचनमङ्गलस्तोत्रं सम्पूर्णम् मङ्गलो भूमिपुत्रस्य विमहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकामविरोधकः लोहितो लोहिताशाक्षो सामगानां कृपाकरः धरात्मजो कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् व्ययं न जायते तस्य धनं शीघ्रम् अवाप्नुयात् धर्मे गर्वसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं तं मङ्गलं परमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नरभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अंगारको महाभागो भगवन् भक्तवत्सलो त्वां नमामि ममाशेषो ममवाञ्छो विनाशयः व्यवरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतीवक्रदुधारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षरात् विरञ्ची शक्वविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः विमदारिद्र्यदुःखेन शत्रुरां च भयाततः एभिर्द्वादशभिः श्लोकैर्ये स्तौति च धरासुतां
मातिं श्रियमवाप्नोति यपरो धनदो युवा इति स्कन्दपुराणे भार्गवप्रोक्तां विनरोत्मोचनमङ्गलस्तोत्रं सम्पूर्णाम्। मङ्गलो भूमिपुत्रस्य विनहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकामविरोधकः लोहितो लोहिताशाक्षो सामगानां कृपाकरः धरात्मजो कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् व्यवं न जायते तस्य धनं शीघ्रम् अवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं तं मङ्गलं परमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नरभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित्। अंगारको महाभागो भगवन् भक्तवत्सलो त्वां नमामि ममाशेषो मर्मांशु विनाशयः वैभवोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतीवक्रदुधारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षरात् विरञ्चि शक्वविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः विमदारिद्र्यदुःखेन शत्रुरां च भयाततः एभिर्द्वादशभिः श्लोकैर्ये स्तौति च धरासुतां मातिं श्रियमवाप्नोति यपरो धनदो युवा इति स्कन्दपुराणे भार्गवप्रोक्तां विनरोत्मोचनमङ्गलस्तोत्रं सम्पूर्णाम्। मङ्गलो भूमिपुत्रस्य विनहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकामविरोधकः लोहितो लोहिताशाक्षो सामगानां कृपाकरः धरात्मजो कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् व्यवं न जायते तस्य धनं शीघ्रम् अवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं तं मङ्गलं परमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नरभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित्। अंगारको महाभागो भगवन् भक्तवत्सलो त्वां नमामि ममाशेषो मर्मांशु विनाशयः वैभवोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतीवक्रदुधारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितक्षरात् विरञ्चि शक्वविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः विमदारिद्र्यदुःखेन शत्रुरां च भयाततः एभिर्द्वादशभिः श्लोकैर्ये स्तौति च धरासुतां
मातिं श्रियमवाप्नोति यपरो धनदो युवा। इति स्कन्दपुराणे भार्गवप्रोक्तां वृणरोत्मोचनमङ्गलस्तोत्रं सम्पूर्णम्।